श्रेयति राजाय विवेकानंद सूरये सच्चित् सुख स्वरूपाय स्वामिने ताप स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतार वरिष्ठाय रामकृष्णाय ते नमः। श्रुतिस्मृतिपुराणानामालयं करुणालयं नमामि भगवत्पादं शंकरं लोकशंकरं। श्री गुरुभ्यो नमः। रामकृष्ण मिशन विवेकानंद शैक्षणिक शोध संस्थानस्य संस्कृत दर्शन विभाग पक्षतः श्रावण पौर्णिमा निमित्तं अर्थात संस्कृत दिन निमित्तं संस्कृत सप्ताहः परिपाल्यमानः वर्तते। अद्य संस्कृत सप्ताहेस्मिन् शारदा शास्त्रार्थ सभा पक्षतः शास्त्रार्थ विचार कर्तव्यः इति धिया वयं सर्वे सम्मिलिताः स्मः। अत्र सर्वेषां अहं स्वागतं वाक्पुष्पैः करोमि। तत्र सभायाः आरम्भः वैदिक मंगलाचरणेन भवतु इत्येतदर्थं वैदिकं मंगलाचरणं मेधासूक्तं पठितुं आहूयन्ते अरुणाभ भट्टाचार्यः, हीरुघोषः, सायनदासः, शाश्वत झा, सौमेन मण्डलः, इमे संयुक्त स्नातकोत्तर छात्राः। कृपया आगत्य अत्र मंगलाचरणं कुर्वन्तु इति संप्रार्थ्यन्ते। गुरुभ्यो नमः। हरिः ॐ। सहना भवतु, सहनौ भुनक्तु, सह वीर्यं करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ यश्छन्दसां ऋषभो विश्वरूपः, छन्दोऽभ्योऽध्यमृतात् सम्बभूव, समीन्द्रो मेधया आस्पृणोतु, अमृतस्य देवधारणो भूयासं, शरीरं मे विचर्षणं, जिह्वा मे मधुमत्तमा, कर्णाभ्यां भूरिविश्रुवम्, ब्रह्मणः कोशोऽसि मेधया पिहितः, श्रुतं मे गोपाय। ॐ शान्ति शान्ति शान्तिः। ॐ मेधा देवी जुषमाणा न आगाद्विश्वाचि भद्रा सुमनस्य माना, त्वया जुष्टानुदमाना दुरुक्तान् बृहद्वदेम विदथे सुवीराः, त्वया जुष्ट ऋषिर्भवति देवि त्वया ब्रह्मा गतश्रीरुतत्वया, त्वया जुष्टश्चित्रं विन्दते वसुसानो जुषस्वद्रविणो न मेधे, मेधां म इन्द्रो ददातु मेधां देवी सरस्वती, मेधां मे अश्विना बुभावा धत्तां पुष्करस्रजा,
अप्सरासु चया मेधा गंधर्वेषु चयन्मनः दैवी ईं मेधा सरस्वती सामा आं मेधा सुरभिर्जुषतागस्वाहा आमा आं मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगती जगम्या ऊर्जस्वती पयसा पिन्वमाना सामा आं मेधा सुप्रतीका जुषन्ताम् ॐ शान्ति शान्ति शान्तिः हरिः ॐ तत्सत् श्रीरामकृष्णार्पणमस्तु। अरुणाभादिभ्यः संयुक्तस्नातकोत्तरछात्रेभ्यः मेधासूक्तपाठेन वैदिकमङ्गलाचरणेन अस्माकं मनः पूतीकृतवद्भ्यः पवित्रं कृतवद्भ्यः पुनः पुनः धन्यवादाः वितीर्यन्ते। इदानीमहम् आचार्यान् नीरजकुमारभार्गवमहोदयान् सम्प्रार्थये ते आगत्य अत्र मञ्चमलङ्कुर्वन्तु इति। सभायाम् उपस्थितेभ्यः आचार्येभ्यः प्रणामः। सर्वेषां च छात्राणां पुनरेकवारमत्र स्वागतमस्ति। अस्माकं संस्कृतदर्शनविभागस्य प्राध्यापकाः डाक्टर् नीरजकुमारभार्गवमहोदयाः अत्र उपस्थिताः सन्ति। सर्वेषाम् आचार्याणामिमे प्रियाः, सर्वेषां वेदान्तच्छात्राणामिमे प्रियतराः, सर्वेषां वैयाकरणच्छात्राणामिमे प्रियतमाः सन्ति। अतः नैकेषु शास्त्रेषु कृतभूरिपरिश्रमाः इमे, नेदं श्लाघनं मन्यन्तां, गुणः अयं गुणिषु विद्यमानः उदीरितः मया केवलम्। ते अधुना अत्यन्तम् अनुग्रहेण अस्मान् व्युत्पत्तिवादस्य अवतरणपङ्क्तेः विमर्शः इति विषयम् आश्रित्य स्ववचोभिः अनुग्रहिष्यन्ति। अतः तान् अहं सम्प्रार्थये कृपया इमं विषयं विस्तरेण प्रतिपाद्य अस्मान् अनुगृह्णन्तु इति। नमस्त्री यतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे नमः सर्वेभ्यः। अहं व्युत्पत्तिवादस्य यः अवतरणग्रन्थः अस्ति तं विषयम् आश्रित्य यथामति स्वकीयान् विचारान् अत्र उपस्थापयामि। तत्र ग्रन्थः अस्ति शाब्दबोधे चैकपदार्थे अपरपदार्थस्य संसर्गः संसर्गमर्यादया भासते इति। अत्र आदौ प्रश्नः समुदेति, गदाधरभट्टाचार्यैः अस्य ग्रन्थस्य प्रणयनं किमर्थं कृतम् इति। तर्हि तत्र एवं विचारः अस्ति, शब्दबोधप्रक्रिया नैयायिकैः उच्यते, पदज्ञानं तु करणं द्वारं तत्र पदार्थधीः, शब्दबोधः फलं तत्र शक्तिधीः सह कारणी। तेन शब्दबोधं प्रति पदज्ञानं करणमस्ति, पदजन्यपदार्थस्मरणं व्यापारः अस्ति, शब्दबोधः फलमस्ति, शक्तिज्ञानं सहकारी कारणमस्ति वृत्तिज्ञानम्। एवं च एतद् ग्रन्थं पठित्वा यदि शब्दबोधं प्रति पदजन्यपदार्थस्मरणं व्यापारः इति यदि स्वीकुर्मः तर्हि
घट पदात यथा घट विषयकः बोधः भवति तथैव आकाश विषयकस्य बोधस्यापि आपत्तिः अस्ति। यतोहि एकः नियमः अस्ति, एक संबंधि ज्ञानम अपर संबंधि स्मारकम इति। घट शब्दस्य यथा तस्य अर्थः संबंधी अस्ति तथैव आकाशोपि संबंधी अस्ति। अतः घटपदज्ञाने सति यथा घटार्थस्य स्मरणं तथैव आकाशार्थस्यापि स्मरणं भवति। ततश्च घटपदेन आकाशविषयकस्य बोधस्य आपत्तिः अस्ति। घटपदेन आकाशविषयकः बोधः नेष्टः, अतः अत्र कश्चित् परिष्कारः क्रियते। ततश्च तत्पदजन्य तद्विषयक शाब्दबोधं प्रति तत्पदनिष्ठ वृत्तिज्ञानाधीन तद्विषयकोपस्थितिः कारणम् इति कार्यकारणभावः स्वीक्रियते। एवं च घटपदनिष्ठ वृत्तिज्ञानेन आकाशस्य उपस्थितिः न भवति, तस्मात् घटपदात् आकाशविषयकस्य बोधस्य आपत्तिः न भवति। किन्तु एवं सति नीलो घटः इत्यादौ नीलाभिन्नः घटः अथवा अभेदसम्बन्धेन नीलविशिष्टः घटः इत्याकारकः बोधः भवति। अस्मिन् बोधे नीलस्यापि प्रतीतिः अस्ति, घटस्यापि प्रतीतिः अस्ति, अभेदस्यापि प्रतीतिः अस्ति। किन्तु अत्र अभेदस्य प्रतीतिस्तु अस्ति, किन्तु अभेदस्य उपस्थिति कस्यापि पदस्य वृत्तिज्ञानेन नास्ति। नीलपदनिष्ठवृत्तिज्ञानेनापि अभेदस्य उपस्थितिः न भवति, घटपदनिष्ठवृत्तिज्ञानेनापि अभेदस्य उपस्थितिः न भवति। यतोहि तत्र नीलपदस्यापि शक्तिः नास्ति, घटपदस्यापि शक्तिः नास्ति। ततश्च वृत्तिज्ञानेन अनुपस्थितस्यापि अभेदस्य शाब्दबोधे भानं भवति, अतः व्यभिचारः समायाति। तदर्थं मीमांसकाः संबंधेषु अपि तत्तत्पदानां वृत्तिं स्वीकुर्वन्ति, किन्तु नैयायिकैः तथा नाङ्गीक्रियते। ततश्च नैयायिकानां मते व्यभिचारः यथावत् अस्ति। तदर्थं नैयायिकैः अत्र उक्तं यत् यथा घटपदेन घटत्वप्रकारकस्य घटविशेष्यकस्य बोधस्य उपपत्तिः भवति, तथैव वैपरीत्यं कुतो न भवति। घटप्रकारकस्य घटत्वविशेष्यकस्य बोधस्य उपपत्तिः कुतो न। घटपदात् घटत्वप्रकारकः घटविशेष्यकः बोधः भवति, घटः इत्याकारकः। कस्यापि जनस्य घटप्रकारकः घटत्वविशेष्यकः बोधः न भवति, सः कुतो न। यतोहि घटत्वस्यापि उपस्थितिः अस्ति, घटस्यापि उपस्थितिः अस्ति, अतः विशेष्य विशेषणभावे कदाचित् वैपरीत्यं स्यात्, किन्तु तथा कुतो न भवति। अतः घटपदेन कदापि घटप्रकारकः घटत्वविशेष्यकः बोधः न स्यात्। तदर्थं नैयायिकैः पुनः कार्यकारणभावे परिष्कारः क्रियते। ततश्च परिष्कृतस्य कार्यकारणभावस्य स्वरूपं भवति तत्पदजन्य तत्प्रकारक तद्विशेष्यक शाब्दबोधं प्रति तत्पदनिष्ठ वृत्तिज्ञानाधीन तत्प्रकारक तद्विशेष्यकोपस्थितिः कारण। एवं च एन पदेन यत्प्रकारक यद्विशेष्यकोपस्थितिः भवति तत्र तत्प्रकारकः तद्विशेष्यकः एव बोधः भवति, अन्यप्रकारकः अन्यविशेष्यकः बोधः न भवति। घटपदेन घटत्वप्रकारक घटविशेष्यकोपस्थितिः भवति, अतः तेन घटत्वप्रकारकः घटविशेष्यकः एव बोधः भवति। किन्तु यदि कस्यचित् भ्रमः, शक्तिज्ञाने भ्रमः सञ्जातः, घटपदं घटविशिष्टघटत्वे सक्तम् इत्याकारकः भ्रमः अस्ति चेत् तस्य पुरुषस्य तु घटपदात् घट
घट प्रकार घटत्व विशेष्य बोधा भवत्येव तच्च इष्टमेव। एवं च सति नीलो घटः इत्यत्र प्रतीयमानः यः अभेदः अस्ति सः प्रकारः अपि नास्ति विशेष्यः अपि नास्ति सः तु संसर्गः अस्ति। वृत्तिज्ञानाधीन पदजन्य पदार्थोपस्थितिः कुत्र कारणमस्ति? प्रकार विषयक बोधं प्रति विशेष विषयक बोधं प्रति कारणमस्ति, संसर्ग विषयक बोधं प्रति कारणं नास्ति। अतः वृत्त्या अनुपस्थितस्यापि संसर्गस्य यदि शब्दबोधे भानं भवति चेत् व्यभिचारः नास्ति। प्रकार रूपस्य अर्थस्य वृत्त्या अनुपस्थितस्य शब्दबोधे भानं भवितुं नार्हति, विशेष्य रूपस्य अर्थस्य वृत्त्या अनुपस्थितस्य शब्दबोधे भानं भवितुं नार्हति, किन्तु संसर्गस्य भाने कोऽपि क्लेशः नास्ति। किन्तु तदा प्रश्नः भवति नीलः घटः इत्यत्र अभेदस्यैव संसर्गस्य भानं कुतः, भेदस्य भानं कुतो न? राज्ञः पुरुषः इत्यत्र भेदस्यैव संसर्गस्य भानं कुतः, अभेदस्य भानं कुतो न? अतः शब्दबोधे प्रतीयमानानां संसर्गानां भाननियामिका या सामग्री अस्ति तां प्रतिपादयितुं गदाधरभट्टाचार्यैः व्युत्पत्तिवादस्य प्रणयनं कृतं। तत्र तेषां प्रथमा पंक्तिः अस्ति शाब्दबोधे चैकपदार्थे अपरपदार्थस्य संसर्गः संसर्गमर्यादया भासते इति। अत्र एकपदार्थे इति सप्तम्यन्तं पदं, सप्तम्याः अनुयोगित्वमर्थः, तत्र प्रकृत्यर्थस्य एकपदार्थस्य निष्ठत्वसम्बन्धेन अन्वयः, ततश्च एकपदार्थे इत्यस्य अर्थः भवति एकपदार्थनिष्ठानुयोगित्वम् अथवा एकपदार्थनिष्ठानुयोगिता। अनुयोगितायाश्च प्रथमान्तार्थे संसर्गे निरूपकत्वसम्बन्धेन अन्वयः भवति, ततश्च एकपदार्थनिष्ठानुयोगिता निरूपकः इति। अपरपदार्थस्य इत्यत्र या षष्ठी अस्ति तस्याः प्रतियोगित्वमर्थः, तत्र च प्रकृत्यर्थस्य अपरपदार्थस्य निष्ठत्वसम्बन्धेन अन्वयः भवति, तेन अपरपदार्थस्य इत्यस्य अर्थः भवति अपरपदार्थनिष्ठप्रतियोगिता। प्रतियोगितायाश्च निरूपकत्वसम्बन्धेन प्रथमान्तार्थे संसर्गे अन्वयः, तेन अपरपदार्थनिष्ठप्रतियोगिता निरूपकः इत्यर्थः समायाति। शाब्दबोधे इत्यस्य अर्थः अस्ति शाब्दबोधनिरूपितत्वं, निरूपितत्वस्य च भासधात्वर्थविषयतायां स्वरूपसम्बन्धेन अन्वयः, ततश्च शाब्दबोधनिरूपिता। ततः पदं परं पदमस्ति संसर्गमर्यादया इति। अत्र संसर्गमर्यादया इत्यस्य अर्थः अस्ति आकाङ्क्षया, अस्य तृतीयान्तस्य पदस्य च आकांक्षा प्रयोज्यत्वम् इत्यर्थः। प्रयोज्यत्वस्यापि भासधात्वर्थविषयतायां स्वरूपसम्बन्धेन अन्वयः, तेन आकांक्षा प्रयोज्या विषयता। विषयतायाश्च आश्रयतासम्बन्धेन प्रथमान्तार्थे संसर्गे अन्वयः भवति। ततश्च अस्याः पङ्क्तेः अर्थः भवति एकपदार्थनिष्ठानुयोगितानुरूपकः अपरपदार्थनिष्ठप्रतियोगितानुरूपकः यः संसर्गः, सः संसर्गः शाब्दबोधनिरूपिता आकाङ्क्षा प्रयोज्या च या विषयता अस्ति तद्वान् भवति। अनुयोगिता इत्यस्य अर्थः विशेष्यता अपि भवति, प्रतियोगिता इत्यस्य अर्थः प्रकारता भवति। ततश्च प्रकारान्तरेण अपि वक्तुं शक्यते एकपदार्थनिष्ठविशेष्यतानुरूपकः अपरपदार्थनिष्ठप्रकारतानुरूपकः यः संसर्गः, सः शाब्दबोधनिरूपिता आकाङ्क्षा प्रयोज्या च या विषयता तद्वान् भवति। अत्र उदाहरणं पश्यामः। नीलो घटः इति उदाहरणमस्ति। अस्मात् वाक्यात् अभेदसंसर्गकः, नीलप्रकारकः,
घट विशेष कहा बोधः भवति, अर्थात अभेद संबंधेन नील विशिष्टः घटः इति बोधः भवति। अत्र नीलघटयोः मध्ये अभेदः संसर्गः अस्ति। तत्र नीलः प्रकारः अस्ति, घटः विशेष्यः अस्ति। तस्मात् एक पदार्थः घट रूपः पदार्थः, तन्निष्ठा विशेष्यता अस्ति, तन्रूपकः संसर्गः अस्ति अभेदः। अपरः पदार्थः अस्ति नीलरूपः पदार्थः, तन्निष्ठा प्रकारता अस्ति, तन्रूपकः अपि अयम् अभेदः अस्ति। तस्मात् अयम् अभेदः कथं भासते? शब्दबोधे आकांक्षया भासते। अर्थात् द्वयोः पदयोः समभिभ्याहारवशादेव अस्य प्रतीतिः भवति, तत्र कस्यापि पदस्य वृत्तिस्वीकरणस्य आवश्यकता नास्ति इति। एवं च अनेन किम् आगतम्? अनेन इदम् आगतम् यत् एकपदार्थनिष्ठानुयोगितानुरूपकः अपरपदार्थनिष्ठप्रतियोगितानुरूपकः यः संसर्गः भवति तस्य वृत्त्याभानं न भवति, आकाङ्क्षयैव सर्वत्र भानं भवति। कदाचित् एकस्यैव संसर्गस्य वृत्त्या तस्यैव च आकाङ्क्षया भानं भवितुम् अर्हति। यथा घटः इति पदमस्ति, घटः इत्यस्मात् एकत्ववान् घटः इति बोधः भवति। तत्र घटेन साकम् एकत्वस्य समवायसंसर्गः अस्ति, घटत्वस्यापि घटेन साकं समवायसंसर्गः अस्ति। घटघटत्वयोः यः समवायः अस्ति सः वृत्तिभाष्यः अस्ति, किन्तु एकत्वघटयोः यः समवायः अस्ति सः आकाङ्क्षाभाष्यः अस्ति। एवं नैयायिकानां व्यवस्था अस्ति, तस्मात् नैयायिकाः वाक्यार्थे प्रतीयमानेषु संसर्गेषु वृत्तिं नैव स्वीकुर्वन्ति, अपि तु आकाङ्क्षाबलात् तेषां भानं स्वीकुर्वन्ति इति व्यवस्था अस्ति। द्वितीयां करोतु। अत्र अयं तु सरलार्थः अस्ति। अत्र प्रश्नः अस्ति एकपदार्थे अथ च अपरपदार्थस्य इति उक्तं, तत्र एकत्वस्य क्व अन्वयः विवक्षितः? पदे अन्वयः विवक्षितः वा पदार्थे अन्वयः विवक्षितः वा? एकं यत् पदं तदर्थनिष्ठ अनुयोगितानुरूपकः, अपरं यत् पदं तदर्थनिष्ठ प्रतियोगितानुरूपकः यः संसर्गः सः शाब्दबोधे आकाङ्क्षया भासते इत्यर्थः विवक्षितः वा? यदि अयम् अर्थः विवक्षितः, अर्थात् एकत्वस्य पदे अन्वयः अस्ति, अपरत्वस्यापि पदे अन्वयः अस्ति, तदा पचति इत्यादौ नैयायिकानां मते विक्लित्यनुकूल व्यापारानुकूल कृतिमान इति बोधः भवति। नैयायिकानां मते धातोः फलं व्यापारश्च अन्वय अर्थः अस्ति, तिङर्थः कृति अस्ति। फलस्य व्यापारे अनुकूलत्वसम्बन्धेन अन्वयः भवति, सः अनुकूलत्वसम्बन्धः वृत्तिभाष्यः नास्ति, आकाङ्क्षाभाष्यः अस्ति। व्यापारस्य कृतौ अन्वयः भवति अनुकूलत्वसम्बन्धेन, सः अनुकूलत्वसम्बन्धः अपि आकाङ्क्षाभाष्यः अस्ति, वृत्तिभाष्यः नास्ति। किन्तु पश्यन्तु अत्र पचपदेन फलव्यापारयोः उपस्थितिः भवति, तस्मात् एकं पदं पच इति पदं, तदर्थः व्यापारः, तन्निष्ठा विशेष्यता अस्ति, तन्निरूपकः संसर्गः अस्ति, अनुकूलत्वसंसर्गः, अपरं पदम् अत्र नास्त्येव। एकेनैव पदेन द्वयोः अर्थयोः उपस्थितिः भवति, तयोः मध्ये परस्परम् अनुकूलत्वसम्बन्धेन विशेष्यविशेषणभावः अस्ति,
सः अनुकूलत्व संबंधः आकांक्षाभास्यः अस्ति। यदि एकत्वस्य अपरत्वस्य च पदे अन्वयः क्रियते चेत् यत्र भिन्नेन भिन्नेन पदेन द्वयोः अर्थयोः उपस्थितिः भवति तयोः मध्ये प्रतीयमानः संसर्गः आकांक्षाभास्यः भवितुम् अर्हति, किन्तु एकेन पदेन उपस्थापितयोः अर्थयोः मध्ये प्रतीयमानस्य संसर्गस्य आकांक्षा संसर्गमर्यादया भानं भवितुं नार्हति, किन्तु पचति इत्यादि पदजन्य बोधे प्रतीयमानस्य अनुकूलत्वस्यापि संसर्गमर्यादया एव भानं भवति, यतो हि अनुकूलत्वे संसर्गे केनापि धातूनां वृत्तिः न स्वीक्रियते। तस्मात् एकत्वस्य अपरत्वस्य च पदे अन्वयः वक्तुं न शक्यते। तर्हि पदार्थे अन्वयः वक्तव्यः। एकः यः पदे अन्वयः क्रियते चेत् अनुगतं लक्षणं वक्तव्यं भवति। तदनुगतं लक्षणं भवति पदविशिष्टः संसर्गः संसर्गमर्यादया भासते। वैशिष्ट्यञ्च स्वप्रयोज्य विशेष्यतानुरूपकत्वं स्वभिन्न पदप्रयोज्य प्रकारतानुरूपकत्वं इति उभयसम्बन्धेन नीलो घटः इत्यत्र समन्वयं पश्यन्तु। नीलघटयोः मध्ये प्रतीयमानः यः अभेदः संसर्गः सः यदि पदविशिष्टः अस्ति चेत् तस्य संसर्गमर्यादया भानं स्वीकर्तुं शक्यते। पदविशिष्टः अस्ति न वा तदर्थं सम्बन्धः गच्छति चेत् पदविशिष्टः अस्ति, न गच्छति चेत् पदविशिष्टः नास्ति। प्रथमः संसर्गः कः अस्ति? स्वप्रयोज्य विशेष्यतानुरूपकत्वं। स्वपदेन घटपदस्य ग्रहणं कुर्वन्तु। स्वं घटति पदं, तत्प्रयोज्य विशेष्यता अस्ति न वा? घटे अर्थे विशेष्यता अस्ति, तस्मात् सा विशेष्यता घटपदप्रयोज्य अस्ति, तन्निरूपकत्वम् अभेदे अस्ति। पुनः स्वपदेन पुनः घटपदं स्वीकुर्वन्तु। स्वं घटिति पदं, तद्भिन्नं पदं नीलपदं, तत्प्रयोज्य प्रकारता अस्ति, तन्निरूपकत्वमपि अत्र अभेदे अस्ति। तस्मात् नीलः घटः इत्यत्र प्रतीयमानः अभेदः पदविशिष्टः अस्ति, अतः तस्य संसर्गमर्यादया भानं स्वीकर्तुं शक्यते। किन्तु पचति इत्यत्र फलव्यापारयोः मध्ये प्रतीयमानः यः अनुकूलत्वसंसर्गः अस्ति सः पदविशिष्टः नास्ति। कुतः? स्वं पचति पदं तत्प्रयोज्या विशेष्यता व्यापारनिष्ठा विशेष्यता, तन्निरूपकत्वम् अनुकूलत्वे अस्ति। पुनः स्वं पचति पदं तद्भिन्नं पदं नास्ति, अतः स्वभिन्नपदाभावात् फलव्यापारयोः मध्ये प्रतीयमानः अनुकूलत्वसंसर्गः पदविशिष्टः नास्ति, अतः तस्य आकाङ्क्षया भानं न स्यात्। किन्तु आकाङ्क्षया एव भानं भवति, तस्मात् अत्र अव्याप्तिः अस्ति, अतः अयं पक्षः त्यज्यते। ततश्च क्व अन्वयः? तर्हि पदार्थे अन्वयः स्वीक्रियते। यदा पदार्थे अन्वयः स्वीक्रियते तदा कथम् अर्थः वक्तव्यः? एकः यः पदार्थः तन्निष्ठाया विशेष्यता, तन्नुरूपकः यः संसर्गः, अथ च तद्भिन्नः यः पदार्थः तन्निष्ठाया प्रकारता, तन्नुरूपकः यः संसर्गः सः संसर्गमर्यादया भासते। अनुगततया वक्तव्यमस्ति चेत् पदार्थविशिष्टः संसर्गः संसर्गमर्यादया भासते। वैशिष्ट्यञ्च स्वनिष्ठविशेष्यतानुरूपकत्वं स्वभिन्नपदार्थनिष्ठप्रकारतानुरूपकत्वम् इत्युभयसम्बन्धेन। अधुना पचति इत्यत्र क्लेशः नास्ति। पचति इत्यत्र प्रतीयमानयोः फलव्यापारयोः मध्ये यः अनुकूलत्वसंसर्गः अस्ति सः पदविशिष्टस्तु नास्ति, किन्तु पदार्थविशिष्टः अस्ति। कथं? पदार्थः व्यापाररूपः पदार्थः, तन्निष्ठा विशेष्यता अस्ति, तन्निरूपकत्वम् अनुकूलत्वे अस्ति। पुनः स्वं व्यापाररूपः पदार्थः,
तद्भिन्ना पदार्थ फलरूपः पदार्थ तन्निष्ठा प्रकारता अस्ति तन्नुरूपकत्वम् अपि अनुकूलत्वे अस्ति तस्मात् फलव्यापारयोः मध्ये यः अनुकूलत्व संसर्गः सः पदार्थ विशिष्टः अस्ति अतः तस्य संसर्ग मर्यादया सर्वैः अपि भानं स्वीक्रियते। किन्तु एवं स्वीकारे सति पुनः नीलो घटः इत्यत्र आपत्तिः भवति। कथं नीलो घटः इत्यत्र पदद्वयं तु अस्ति किन्तु पदार्थः तु एकः एव अस्ति। यः नीलः अस्ति स एव घटः, यश्च घटः स एव नीलः अस्ति। पदार्थः एकः अस्ति अत एव अभेदोऽपि अस्ति। यदि पदार्थयोः मध्ये भेदः स्यात् तर्हि अभेदः संसर्गः न स्यात्। तस्मात् नीलः घटः इत्यत्र पदभेदसत्त्वेऽपि पदार्थे भेदः नास्ति। एवं च नीलो घटः इत्यत्र प्रतीयमानः अभेदः पदार्थविशिष्टः न भविष्यति तर्हि तस्य संसर्गमर्यादया भानं न स्यात्। अतः पदार्थे अन्वयः अपि स्वीकर्तुम् अशक्यः अस्ति। तस्मात् पदे अपि अन्वयः न सम्भवति, पदार्थे अपि अन्वयः न सम्भवति, तर्हि क्व अन्वयः स्वीकार्यः? तर्हि पदार्थतावच्छेदके अन्वयः स्वीक्रियते। यदा एकत्वस्य अपरत्वस्य पदार्थतावच्छेदके अन्वयः स्वीक्रियते तदा कथम् अर्थः? तर्हि एकं यत् पदार्थतावच्छेदकं तदवच्छिन्न विशेष्यतानुरूपकत्वम्, अपरं यत् पदार्थतावच्छेदकं तदवच्छिन्न प्रकारतानुरूपकत्वं यस्मिन् संसर्गे अस्ति सः संसर्गः आकांक्षया भासते। अनुगततया वक्तव्यमस्ति चेत् पदार्थतावच्छेदकविशिष्टः संसर्गः संसर्गमर्यादया भासते। पदार्थतावच्छेदकविशिष्टः संसर्गः संसर्गमर्यादया भासते। वैशिष्ट्यञ्च स्वावच्छिन्न विशेष्यतानुरूपकत्वं स्वभिन्न धर्मावच्छिन्न प्रकारतानुरूपकत्वम् इति उभयसम्बन्धेन। अधुना नीलो घटः इत्यत्र समन्वयं पश्यन्तु। नीलः घटः इत्यत्र यद्यपि पदार्थः एकः अस्ति किन्तु पदार्थतावच्छेदकं घटत्वम् अस्ति नीलत्वञ्च अस्ति। एवं च घटे या विशेष्यता अस्ति सा घटत्वावच्छिन्ना अस्ति, नीले या प्रकारता अस्ति सा नीलत्वावच्छिन्ना अस्ति। एवं च स्वं घटत्वम् एकं यत् पदार्थतावच्छेदकं घटत्वरूपं पदार्थतावच्छेदकम् एकं यत् पदार्थतावच्छेदकं किं घटत्वं तदवच्छिन्ना विशेष्यता अस्ति तन्निरूपकत्वम् अभेदे अस्ति। पुनः स्वं घटत्वं तद्भिन्नधर्मः नीलत्वं तदवच्छिन्ना प्रकारता अस्ति तन्निरूपकत्वम् अपि अभेदे अस्ति। तस्मात् नीलः घटः इत्यत्र प्रतीयमानः अभेदः पदार्थतावच्छेदकविशिष्टः अस्ति तस्मात् तस्य संसर्गमर्यादया भानं भवति। अधुना पचति इत्यत्रापि क्लेशः नास्ति यतोहि तत्र पदार्थभेदः अस्ति पदार्थतावच्छेदकभेदः अपि अस्ति। विशेष्यता व्यापारत्वावच्छिन्ना अस्ति, प्रकारता फलत्वावच्छिन्ना अस्ति। अतः पचति इत्यत्र फलव्यापारयोः मध्ये प्रतीयमानः अनुकूलत्वसंसर्गः व्यापारत्वावच्छिन्न विशेष्यतानुरूपकः अस्ति, फलत्वावच्छिन्न प्रकारतानुरूपकः अस्ति, अतः सः अपि पदार्थतावच्छेदकविशिष्टः अस्ति, अतः तस्य संसर्गमर्यादया भाने क्लेशः नास्ति। तस्मात् अत्र पर्यन्तं कोऽपि क्लेशः नास्ति। किन्तु व्युत्पत्तिवादे एव एकं वाक्यम् आगतं, सम्पन्नो व्रीहिः वेदाः प्रमाणम् इत्यादीनि वाक्यानि सन्ति। सम्पन्नो व्रीहिः इति वाक्यस्य प्रयोगः एकस्याः व्रीहिव्यक्तेः तात्पर्येण नोक्तं, बहूनां सम्पन्नत्वे एव एवं भूताः प्रयोगाः भवन्ति। ततश्च सम्पन्नो व्रीहिः इत्यत्र ब्रीहि पदोत्तर सुप्रत्ययेन उपस्थाप्यस्य एकत्वस्य ब्रीहौ अन्वयः न भवति तेषां बहुत्वात्, ततश्च ब्रीहित्वे अन्वयः नैयायिकैः अङ्गीक्रियते।
एकत्वस्य ब्रीहित्वे पर्याप्ति संबंधेन वा स्वरूप संबंधेन वा अनुभयः समवायेन वा अनुभयः स्वीक्रियते। ततश्च एकत्वस्य ब्रीहित्वे यः अनुभयः अस्ति पर्याप्ति संबंधेन सः पर्याप्ति रूपः संबंधः अपि आकांक्षा भाष्य अस्ति तत्र कस्यापि पदस्य वृत्तिः नास्ति किंतु सः पदार्थता वच्छेदक विशिष्टः भवितुं नार्हति। एकः नियमः अस्माभिः पठितः अस्ति यत् अनुलिख्यमाना जातिः स्वरूपेण प्रतिभाति। ब्रीहिपदेन ब्रीहित्व विशिष्टस्य उपस्थिति भवति ब्रीहित्वस्य ब्रीहित्वत्वेन उपस्थिति नैव भवति स्वरूपेणैव उपस्थितिः भवति। एकत्वस्य च ब्रीहित्वे अन्वयः कर्तव्यः अस्ति अतः अत्र एकः पदार्थः ब्रीहित्वरूपः पदार्थः अत्र पदार्थता अवच्छेदकं नास्त्येव। ब्रीहिपदार्थः भवति चेत् तत्र पदार्थता अवच्छेदकं ब्रीहित्वं ब्रीहित्वे अन्वयः कर्तव्यः अस्ति चेत् पदार्थपदेन ब्रीहित्वस्य ग्रहणं कर्तव्यं तत्र च किमपि पदार्थता अवच्छेदकं नास्ति यतो हि ब्रीहित्वस्य स्वरूपेणैव भानं भवति। एवमेव चैत्रस्य गुरुकुलं इतोपि वक्तुं शक्यते वा चैत्रस्य किञ्चित् इतोपि उच्यते चैत्रस्य गुरुकुलम् इत्यत्रापि चैत्रस्य गुरुत्वे अन्वयः भवति चैत्रनिरूपित गुरुत्ववत् कुलम् इति बोधः भवति गुरुत्वस्यापि उपस्थितिः स्वरूपेण भवति तर्हि तत्रापि पदार्थतावच्छेदकं नास्ति। अतः एतेषु स्थलेषु पुनः दोषाः भवन्ति तदर्थं पुनः अत्र परिष्कारः अस्ति ततश्च उपस्थितौ एकत्वस्य अपरत्वस्य अन्वयः अस्ति तेन उपस्थितीय विशेषता विशिष्टः संसर्गः संसर्गमर्यादया भासते। एवम् इतोपि केचन परिष्काराः सन्ति संक्षेपेण अत्रैव उक्त्वा अत्रैव विरमामि। नमः सर्वेभ्यः। व्युत्पत्तिवादस्य अवतरणपङ्क्तेः विमर्शं कृतवद्भ्यः आचार्येभ्यः डॉक्टर नीरजकुमार भार्गव महोदयेभ्यः पुनः पुनः धन्यवादाः। यदि अत्र केचित् प्रतिपादिते विषये पिप्रच्छवः सन्ति चेत् पृच्छन्तु। आचार्यैः स्वनिरूपणद्वारा शक्तिः कार्यानुमेया इति न्यायेन आरम्भे मया वर्णनं कृतं तस्य सार्थक्यं प्रदर्शितमस्ति। अतः भूयो भूयः पुनः पुनः धन्यवादार्हाः ते। अत्र अस्मिन् कार्यक्रमे इदानीम् उपस्थिताः सन्ति अस्माकं राकेशदास महोदयाः तेषामपि स्वागतम्। शिशुर्वेत्ति पशुर्वेत्ति वेत्तिगानरसं फणी इत्येवम् आभाणकं प्रसिद्धमस्ति सुभाषितमस्ति। इदानीं गीतरसास्वादं गायनरसास्वादं कर्तुं वयं सिद्धाः स्मः। अम्बास्तोत्रम् इति आश्रित्य कालिदासकृतं स्तोत्रमाश्रित्य तन्मयविश्वासः अत्र प्रस्तोतुम् आहूयते। संयुक्तस्नातकोत्तरछात्राः तन्मयविश्वासः चेटी भवन्निखिलखेटी कदम्बतरुवाटी शुनाकपटली कोटीरचारुतरकोटीमणिकिरणकोटीकदम्बितपदा पाटीरगन्धिकुचशाटी कवित्वपरिपाटी मगाधीपसुता घोटी कुलादधिकधाटी मुदारमुखवीटी रसेन तनुता
उलाति गामी भयतुला वलि ज्वलन कीला निज स्तुति विधौ कोलाहलक्षपित काला मरी कुशल कीला पोषण नभा स्थूला कुचे जलदनीला कचे कलितलीला कदंब विपिने शूलायुध प्रणतिशीला विभातु हृदि शैलाधिराजतनया यत्राशयो लगति तन्ना गजावसतु कुत्रापि निस्तुलशुका सूत्रामकालमुखसत्राशन प्रकरसूत्राणकारि चरणा छत्रानिलाति रयपत्राभिराम गुणमित्रामरि समवधु कुत्रा सहन्मणि विचित्राकृति स्फुरित पुत्रादिदान निपुणा द्वैपायन प्रभृति शापायुध त्रिदिवसोपान धूलि चरणा पापापहस्वमनुजापानुलीन जनता पापनोदनिपुणा नीपालया सुरभिधूपालिका दुरितकूपा दुदंचयतु मां रूपाभिका शिखरि भूपालवंशम मणिदीपायिता भगवती यालीभिरात्मतनुताली सकृत् प्रियकपाली सुखेलति भव व्यालीनकुल्यसितचूली भरा चरणधूलीलसन्मुनिवरा बाली भृतिश्रवसिताली दलं वहति याली कशोभितिलका साली करतु मम काली मनस्वपदनालीकसेवन विधौ न्यंकाकरेव पुषिकं काल पुषिकं कादिपक्षि विषये त्वं कामनामयसि किं कारणं हृदय पंकारि मेहि गिरिजा शंकाशिला निशितटंकायमान पद संकाशमान सुमनो झंकारि मानततिमंकानुपेत शशि संकाशि वक्त्र कमला कंबावती समविडुंबा गलेन नवतुंबा भवीन सविधा शंबाहुले यशशिबिंबाभिराम मुख संबाधितस्तन भरा अंबाकुरंग मद जंबाल रोचिरिहलंबाल का दिशतु मे बिंबाधरा विनत शंबायुधादिनि कुरुंबा कदंब विपिने इंधान कीर मणि बंधा भवे हृदय बंधावती वरसिका संधावती भुवन संधारणे प्यमृत सिंधावुदार निलया
गंधानुभान मुहुरंधालिवीत कच बंधा समर्पयतु मे संधाम भानुमपि संधानमाशु पदसंधानमप्यगसुता पदसंधानमप्यसुगता पदसंधानमप्यसुगता। अम्बास्तोत्रम् उत्कृष्टया रीत्या गीतवते प्रियाय तन्मयाय भूयो भूयः धन्यवादाः। पुनरधुना शाब्दबोधे मुख्य विशेष्यता विचारः इत्यमुं विषयमाश्रित्य वासुदेवः गरायी महोदयः अत्र प्रस्तोष्यति। तमहं मनुरुन्धे अत्रागत्य स्वीयं शास्त्रार्थं प्रस्तोतुम्। वंदे गुरुं शिवं सांबं दक्षिणामूर्तिम अव्ययं यद्वंदनेन मंदोपि विन्देत् गुरु समानतां। उपमंचं विराजमानान् विद्वत्तल्लजान् आचार्यवरान् पदवाक्यपारावारिणान् अस्मद्गुरुचरणांश्च प्रणम्य शाब्दबोधे मुख्य विशेष्यता विचारः इति विषयमादाय मया वादः उपस्थाप्यते। तत्र शाब्दबोधे विशेष्य विशेषण विषये शास्त्रसंप्रदाये त्रीणि मतानि विद्यन्ते। तत्र वैयाकरणास्तावत् धात्वर्थ व्यापारमुख्य विशेष्यक शाब्दबोधं स्वीकुर्वन्ति, नैयायिकास्तावत् प्रथमान्तार्थ मुख्य विशेष्यक शाब्दबोधं स्वीकुर्वन्ति, मीमांसकास्तावत् आख्यातार्थ भावना मुख्य विशेष्यक शाब्दबोधं स्वीकुर्वन्ति। तत्र अस्मिन् वादे वैयाकरणमतं सिद्धान्तत्वेन नैयायिकमतं च पूर्वपक्षत्वेन उपस्थाप्यते। शाब्दबोधः इत्यस्य शब्दात् जायमानः बोधः इत्यर्थः। शब्दात् आगतः इत्यर्थे तत आगतः इति सूत्रेण शब्दशब्दात् अणप्रत्यये शाब्दशब्दः निष्पद्यते। ततश्च शाब्दश्च असौ बोधः इति शाब्दबोधः। तत्र शब्दश्च वाक्यम् एवञ्च शाब्दबोधः इत्यस्य वाक्यबोधः इत्यपि अपरं नाम। एवं शाब्दबोधः इत्यस्यैव वाक्यबोधः वाक्यार्थबोधः अन्वयबोधः इत्यपि नाम भवति। तत्र किन्नाम वाक्यमिति जिज्ञासायाम् एकतिं वाक्यमिति उच्यते। एवञ्च वैयाकरणैः शाब्दबोधे धात्वर्थव्यापारस्य मुख्यविशेष्यत्वम् अङ्गीक्रियते, अतः एकतिं वाक्यमित्यस्य एकं तिङ् यस्मिन् तत् एकतिं तच्च वाक्यं तस्यैव तात्पर्यार्थौ भवति। एकतिङन्तार्थ मुख्यविशेष्यकबोधजनकपदसमूहः वाक्यमिति। एवञ्च वैयाकरणैः शाब्दबोधे धात्वर्थव्यापारस्य मुख्यविशेष्यत्वस्वीकारात् रामः तण्डुलं पचति, रामेण तण्डुलः पच्यते इत्युभाभ्यामपि वाक्याभ्यां रामाभिन्नैककर्तृक तण्डुलकर्मक वर्तमानकालिक विक्लित्यनुकूलव्यापारः इति व्यापारमुख्यविशेष्यकशाब्दबोधः भवति। तत्र नैयायिकाः केवलं चैत्रः इति उच्यमाने तत्र प्रथमान्तार्थस्य चैत्रस्य विशेष्यवाचकसामग्री अभावात् तत्र प्रथमान्तार्थः एव मुख्यविशेष्यतया भासते। एवञ्च चैत्रः इत्यस्मात् एकत्वविशिष्टचैत्रः इति प्रथमान्तार्थमुख्यविशेष्यकशाब्दबोधो भवति। अपि च को वेदमधीतिति जिज्ञासायां तत्र कर्ता जिज्ञासितः, अतः मैत्रः इति प्रतिवचनं सङ्गच्छते जिज्ञासं समाधत्ते, न तु मैत्रकर्तृकम् अध्ययनमिति क्रियाप्रधानं प्रतिवचनम्। अतः एतादृशेषु स्थलेषु प्रथमान्तार्थमुख्यविशेष्यकशाब्दबोधदर्शनात् श्रवणात् अन्यत्रापि लाघवात् प्रथमान्तार्थमुख्यविशेष्यकशाब्दबोधः एव स्वीकार्यः इति नैयायिकाः वदन्ति। परन्तु एतत् समीचीनं नास्ति, युक्तियुक्तं नास्ति। कुतः इति चेत् तत्र वार्तिककारेण यत्र क्रियापदं न श्रूयते वाक्ये तत्र अस्तिर्भवन्ति परः प्रथमपुरुषः अप्रयुज्यमानोऽप्यस्ति इति वार्तिककारेण उक्तमस्ति। महाभाष्यकारेणापि न हि क्रियाविनिर्मुक्तं वाक्यमस्ति इति उक्तमस्ति।
अतः एतादृश प्रामाण्यात् यत्र किमपि क्रियापदं न श्रूयते तत्रापि अस्ति क्रियायाः भवति क्रियायाः वा अध्याहार संभवेन तत्रापि व्यापार मुख्य विशेषक शब्दबोध भवति। एवञ्च चैत्रः एव केवलं चैत्रः इति उच्यमाने तत्रापि सामान्यतः क्रियायाः जिज्ञासायां अस्ति क्रियायाः भवति क्रियायाः वा अध्याहारेण चैत्रकर्तृक सत्तानुकूल व्यापारः इति व्यापार मुख्य विशेषक शब्दबोध संभवति। अपि च को वेदम् अधीते इत्यत्रापि मैत्रः वेदम् अधीते इति पूर्णं वाक्यमस्ति। तत्रापि यदि केवलं मैत्रः इति उच्यते तत्र क्रियाकर्मणोः अध्याहारेण वाक्यं पूरणीयमस्ति। एवं क्रियाकर्मणोः यदा अध्याहारः भवति तदा व्यापार मुख्य विशेषक शब्दबोध संभवति। एवञ्च यत्र क्रियापदं न श्रूयते तत्र योग्यक्रियायाः अध्याहारः कर्तव्यः ततश्च व्यापार मुख्य विशेषक शब्दबोधः साधनीयः अस्ति। परन्तु अस्मिन् अर्थे नैयायिकाः न रमन्ते। ते वदन्ति यत् त्रयः कालाः इत्यादौ योग्यक्रियायाः अन्वयभावेन तत्र कापि क्रिया एव अध्याहर्तुं न शक्यते इत्यतः त्रयः कालाः इति क्रियारहितमेव वाक्यम्। एवञ्च क्रियारहितस्य वाक्यस्य सत्त्वात् क्रियाविनिर्मुक्तं वाक्यं न भवति इति वचनं न साधु न सङ्गच्छते। अपि च यदि सदैव क्रियायाः एव प्राधान्यम् उच्यते वाक्ये तदा प्रयातिपुरुषस्तस्य चरणौ अभिवादये इत्येकं वाक्यमस्ति। तत्रापि तच्छब्देन प्रधानस्य परामर्शत्वात् तच्छब्देन अत्र पुरुषस्य ग्रहणाभावात् तेन सह चरणाभ्याम् अन्वयासम्भवात् वाक्यार्थः एव अनुपपन्नः भवति। अतः क्रियाविनिर्मुक्तमपि वाक्यं भवति। तत्र च प्रथमान्तार्थस्य मुख्यविशेष्यत्वसम्भवात् अन्यत्रापि प्रथमान्तार्थमुख्यविशेषक शब्दबोधः स्वीकार्यः इति। तत्र एतदपि अयुक्तमेव अस्ति यतोहि तत्र किमुक्तमस्ति त्रयः कालाः इत्यादौ योग्यक्रियायाः अन्वयाभावेन क्रिया एव अध्याहर्तुं न शक्यते इति नैयायिकैः प्रतिपादितमस्ति। परन्तु अत्रापि योग्यक्रियायाः अन्वयः सम्भवति तत्र नैयायिकैः एव न शक्यते इति वक्तव्यं। त्रयः कालाः इत्यादौ अस्ति भवति क्रियायाः अन्वयः सम्भवेऽपि जानाति ज्ञायन्ते इति जानाति क्रियायाः अध्याहारः सम्भवति ततश्च त्रयः कालाः ज्ञायन्ते एवं व्यापारमुख्यविशेषक शब्दबोधः सम्भवति। अपि च प्रयातिपुरुषस्तस्य चरणौ अभिवादय इत्यत्रापि तच्छब्देन प्रधानस्य परामर्शत्वात् क्रियायाः एव परामर्शः भवितुम् अर्हति तेन पुरुषस्य ग्रहणाभावेन चरणाभ्यां सह तस्य अन्वयः न सम्भवति ततश्च वाक्यार्थः अनुपपन्नः इति यदुक्तं तदपि असङ्गतमेव यतोहि तत्र अपरमपि वाक्यमस्ति पटलोपत्रं पित्तघ्नं नाडितस्य कफापः इति एकं वाक्यमस्ति। अपरं वाक्यमस्ति चैत्रौ ग्रामं गतः तत्र मैत्रः किं कुरुते अधुना एवम् इत्युभयत्रापि तच्छब्देन विशेषणस्य परामर्शः दृष्टः अस्ति। एवञ्च सर्वनाम्नं चोत्सर्गतः प्रधानपरामर्शित्वात् इति यः नियमः अस्ति सः नियमः औत्सर्गिकः अस्ति सामान्यः अस्ति विशेषस्थले विशेषणस्यापि परामर्शः भवितुमर्हति। अतः एतादृशप्रामाण्यात् सर्वत्रैव व्यापार प्रथमान्तार्थमुख्यविशेषक शब्दबोधः भवति इति न वक्तव्यम्। अपि च वैयाकरणनये आख्यातार्थसङ्ख्यायाः कर्तरि अथ च कर्मणि अन्वयः सम्भवति ततश्च अस्माकं नये कार्यकारणभावः एवं भवति आख्यातार्थसङ्ख्याप्रकारकबोधं प्रति आख्यातार्थकर्तृकर्म उपस्थितिः कारणम्। परन्तु नैयायिकानां किमस्ति तेषां प्रथमान्तार्थमुख्यविशेषक शब्दबोधः भवति अतः आख्यातार्थसङ्ख्यायाः प्रथमान्तार्थे एव अन्वयो वक्तव्यः ततश्च आख्यातार्थसङ्ख्याप्रकारकबोधं प्रति प्रथमान्तपदजन्य उपस्थितिः कारणमिति कार्यकारणभावः वक्तव्यः। परन्तु एतादृशकार्यकारणभावस्वीकारे दोषः भवति यथा चन्द्र इव मुखं दृश्यते इत्यत्र अत्र मुखे संख्या आख्यातार्थसङ्ख्यायाः अन्वयः मुखे अस्ति परन्तु चन्द्रेपि आख्यातार्थसङ्ख्यायाः अन्वयो प्राप्नोति यतोहि चन्द्रोपि प्रथमान्तपदोपस्थाप्यः अस्ति। ततश्च चाक्षुषज्ञाननिरूपितविषयता वा चन्द्रप्रतियोगिकसादृश्यवदेकत्वविशिष्टं मुखमिति
इष्ट शब्दबोधः न स्यात्। अपि च देवदत्तः भुक्त्वा व्रजति इत्यत्रापि भोजन उत्तरकालवृत्ति यः संयोगानुकूल व्यापारः तादृश तदनुकूलकृत्याश्रयः एकत्वविशिष्टः देवदत्तः इति यः शब्दबोधः इष्टः अस्ति सोपि न भवति, यतो हि अत्र देवदत्तो भुक्त्वा व्रजति इत्यत्र प्रथमान्तम् अस्ति देवदत्तः इत्यपि पदं, किञ्च भुक्त्वा इत्यपि प्रथमान्तम् अस्ति। ततश्च भुक्त्वा इत्यस्य भोजनमित्यर्थः, एवञ्च देवदत्तस्य उपस्थितिः प्रथमान्तपदजन्या अस्ति, किञ्च भोजनस्यापि उपस्थितिः प्रथमान्तपदजन्या अस्ति। भोजने सङ्ख्यान्वयः कुतः न भवति इति दोषः आगच्छति। अतः एतादृशदोषनिराकरणाय नैयायिकैः कार्यकरणभावे परिष्कारः कर्तव्यः अस्ति। ततश्च कर्मत्वा आख्यातार्थसङ्ख्याप्रकारकबोधं प्रति कर्मत्वाद्यनवरुद्धः प्रथमान्तपदोपस्थाप्यः कारणम् एवं कार्यकारणभावः वक्तव्यः। तत्र कर्मत्वाद्यनवरुद्ध इत्यस्य इतरविशेषणत्वेन तात्पर्याविषयः इत्यर्थः, एवञ्च भोजनस्य तत्र चन्द्रस्य इवार्थे सादृश्यप्रतियोगित्वसम्बन्धेन अन्वयः अस्ति, अतः तत्र सङ्ख्यान्वयो न भवति। भोजनस्यापि तत्र भुक्त्वा इत्यत्र भोजनस्यापि क्त्वार्थे अन्वयः अस्ति, अतः तत्र तत्रापि सङ्ख्यायाः अन्वयो न भवति। अतः नैयायिकैः आख्यातार्थसङ्ख्यानिष्ठप्रकारतानिरूपितविशेष्यतासम्बन्धेन शब्दबुद्धिं प्रति विशेषणावृत्तिविशेष्यतासम्बन्धेन प्रथमान्तपदजन्योपस्थितिः कारणम् एवं दीर्घकार्यकारणभावः वक्तव्यः। अस्माकं तु आख्यातार्थसङ्ख्याप्रकारक शब्दबोधं प्रति आख्यातार्थकर्तृकर्म उपस्थितिः कारणम् एवं लाघव कार्यकारणभावे शरीरकृतलाघवं विद्यते वैयाकरणनये, नैयायिकानां नये तु कार्यकारणभावे शरीरकृतगौरवम् अस्ति। अपि च प्रथमान्तार्थस्यैव मुख्यविशेषत्वस्वीकारे पश्य मृगो धावति इत्यादौ वाक्यभेदप्रसङ्गः भवति, अतः सर्वत्रैव धात्वर्थव्यापारमुख्यविशेषक शब्दबोधः स्वीकार्यः इत्युक्त्वा अत्रैव विरमामि। अस्माकं प्रियः वासुदेवः शाब्दबोधे मुख्यविशेष्यताविचारः इत्यमुं विषयम् अत्यन्तं लीलया व्याख्यातवान् अस्ति, तस्मै धन्यवादाः। पुनः वेदापौरुषेयत्वविचारः वेदान्तिनां मीमांसकानां च मतमाश्रित्य उपस्थाप्यते अस्माकं प्रभातकुमारमण्डलमहोदयेन। अहं तम् अनुरुन्धे अत्रागत्य विषयम् उपस्थापयतु इति। भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः, तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीं मुकुन्द ब्रह्मेन्द्रस्फुटमकुटनीराजितपदां। नमस्सभायै समायोजितायाम् अस्यां शारदाशास्त्रार्थसभायां मम प्रतिपाद्यमानविषयस्तावत् वेदापौरुषेयत्ववादः। किं वेदः पौरुषेयः, आहोस्मित् अपौरुषेयः इति महान् विषयः तत्र तत्र दर्शनेषु विचारितश्च। मया तावत् सर्वदर्शनसङ्ग्रहं शास्त्रयोनित्वाधिकरणञ्च आदाय अयं विषयः प्रस्तूयते। तत्र प्रथमं तावत् वेदो नाम कः यमादाय अयं पौरुषयो वा अपौरुषयो वा इति विचारः प्रवर्तितः। प्रसिद्धः श्लोकः, प्रत्यक्षेणानुमित्या वा यस्तुपायो न विद्यते एनं विदन्ति वेदेन तस्माद् वेदस्य वेदता इति। तथा च प्रत्यक्षानुमानाभ्याम् अनवगत उपायार्थबोधकः ग्रन्थः वेदः। अपरमपि लक्षणं प्रसिद्धम्, इष्टप्राप्ति अनिष्टपरिहारयोः अलौकिकम् उपायं यः वेदयति स वेदः। भाष्यकाराः शङ्कराचार्याः अपि बृहदारण्यक उपनिषद्भाष्ये आहुः, सर्वोऽप्यं वेदः प्रत्यक्षानुमानाभ्याम् अनवगत इष्टानिष्टप्राप्तिपरिहारोपायप्रकाशनपरः इति। स च अयं वेदः परमप्रमाणभूतः पूर्वोत्तरमीमांसयोः। तत्र
प्रमाणांतरापेक्षया च अस्य प्रावल्यं निरूपितं नु किमयं वेदः स्वतः एव प्रमाणभूतः अथवा पुरुषविशेषकर्तृकत्वात् इत्यत्रैव दार्शनिकाः विवदन्ते तत्र नैयायिकाः वेदाः पौरुषेयाः अनित्याः ईश्वरतत्वाच्च प्रमाणभूताः इति कथयन्ति एवं हि ते लक्षयन्ति आप्तवाक्यं शब्दः वाक्यं पदसमूहः आप्तस्तेऽर्थवक्ता इति स च आप्तः लोके अनिश्चितः तथा हि कश्चित् यथार्थं जानीयात् ज्ञात्वा वदेदपि अन्यस्तु न जानीयात् अथवा कश्चित् यथार्थं ज्ञात्वापि न वदेत् कश्चित् यथार्थं ज्ञात्वा अन्यथा वदेत् अतः लौकिकं वाक्यं सर्वमेव प्रमाणमिति नास्ति तत् आप्तोक्तमेव वाक्यं प्रमाणं भवति वैदिकं तु वाक्यं ईश्वरोक्तत्वात् सर्वमेव प्रमाणम् ईश्वरस्य सर्वज्ञत्वात् भ्रमप्रमादादयः ये पुरुषदोषाः सन्ति ते ईश्वरेण सम्भवन्ति अतः तदीयं वाक्यं सर्वमेव प्रमाणम् एवं भूतः वेदः शब्दरूपः अनित्यश्च तत्र नैयायिकानाम् अभिप्रेतम् अनित्यत्वं नाम क्षणिकत्वमिति वक्तव्यं क्षणिकत्वं नाम त्रिक्षणावस्थायित्वं नाम प्रथमे क्षणे शब्दस्य उत्पत्तिः द्वितीये क्षणे स्थितिः तृतीये च विनष्टिः एवं रूपम् अनित्यत्वं ते इच्छन्ति एतद्विपरीततया मीमांसकाः वेदाः अपौरुषेयाः नित्याश्च इति कथयन्ति तथा हि तेषां प्रसिद्धम् अनुमानं वेदः अपौरुषेयः सम्प्रदायाविच्छेदे सति अस्मर्यमाणकर्तृकत्वाद् इति वस्तुतस्तु अत्र कः आशयः इति चेत् यत्र ग्रन्थे ग्रन्थादौ अन्ते अवान्तरप्रकरणान्ते वा ग्रन्थकर्त्रा स्वनामोल्लेखः कृतः तत्र पौरुषेयत्वे कश्चिदपि सन्देहः न भवति यत्र तु ग्रन्थकर्ता स्वनामोल्लेखः न कृतः तत्रैव सन्देहः जायते तत्रापि यत्र सम्प्रदायाविच्छेदेन कर्ता स्मर्यते तत्र न सन्देहः यथा अष्टाध्यायादिषु वेदे तु सम्प्रदायाविच्छेदेऽपि कर्ता न स्मर्यते इति कर्तुः अस्मरणं कर्तुरभावमिव गमयति इति मीमांसकाः कथयन्ति ननु कदाचित् अनादरवशात् स न स्मर्यति इत्यपि सम्भवति यथा प्राचीनकूपादिषु भवति तत्र इति यदि उच्यते तदा किं वक्तव्यं यथा साहसपूर्णं वचनमिति वक्तव्यं यतोहि यस्य वेदस्य अक्षरशः अपि विकारः मास्तु इति धिया पदक्रमादयः पाठाः महर्षिभिः निर्णिताः निरूपिताः तैः वेदस्य कर्ता न स्मर्यते इति वचनम् असम्भवमेव तत् न सम्भवति अतः वेदः अपौरुषेयः इति मीमांसकाः नैयायिकाः अत्र असिद्धः अयं हेतुः इति कथयन्ति किञ्च वर्णानां नित्यत्वाद् अनित्यत्वादपि वेदः पौरुषेयः इति सिद्ध्यति यतोहि वर्णानाम् अनित्यतया वर्णराशिसमुदायस्य वर्णराशिसमूहस्य वर्णराशिरूपस्य वेदस्यापि अनित्यता भवति अपि च काठक कालापतैत्र्यादिसमाख्याः ये शब्दाः सन्ति तेऽपि वेदस्य पौरुषयत्वमिव गमयन्ति इति नैयायिकाः कथयन्ति अत्र कश्चन संशयो जायते यदि ईश्वरः वेदं रचयति इति उच्यते तदा सन्देहो भवति ईश्वरस्य तालवादिस्थानं तु नास्ति तर्हि कथं तज्जन्य उच्चारणविषयत्वं स्याद् वेदस्य तत्र नैयायिकाः एवं समाधानं तत्र यच्छन्ति यत् यद्यपि परमात्मा परमेश्वरः स्वभावतः अशरीरः तथापि भक्तानुग्रहार्थं स लीलाविग्रहं धरति इति वक्तुं शक्यते अतः पौरुषेयत्वे अतः अपौरुषेयत्वे प्रमाणाभावात् स्वपक्षे च पौरुषेयत्वे वेदवाक्यानि पौरुषेयानि वाक्यत्वात् कालिदासवाक्यवत् इत्यादि अनुमानप्रमाणसत्वात् वेदाः पौरुषेयाः इति कथयन्ति नैयायिकाः तेषाम् अभिमतं पौरुषेयत्वं नाम भ्रमप्रमादादि दोषजातशून्यपुरुषविरचित अनुपूर्वविशिष्टत्वम् इति वक्तव्यम् अत्र नैयायिकाः पृच्छन्ति तत्र भवद्भिः यत् पौरुषेयत्वं साधयितुम् इष्टं तत् किं पुरुषात् उत्पन्नत्वमात्रम् अर्थात् पुरुषोच्चारणविषयत्वमात्रं यदि तथा उच्यते तर्हि अथवा यदि तथा उच्यते तर्हि अस्माकं पक्षिणहानिः यतोहि तादृशपौरुषेयत्वस्वीकारे पुरुषस्वातन्त्र्याभावेन अस्मदभिमत अपौरुषेयत्वाङ्गीकारे न कश्चित् दोषः अथ यदि उच्यते प्रमाणान्तरेण अर्थमुपलभ्य तत्प्रकाशनाय रचितत्वं पौरुषेयत्वमिति तदा प्रश्नो भवति किम् अनुमानप्रमाणेन तत्र अर्थोपलब्धिः अथवा अन्येन प्रमाणेन
उभयथा भी वक्तुं न शक्यते। यतो हि प्रमाणांतर अगोचरार्थ प्रतिपादकम् हि वाक्यं वेदवाक्यं तत् प्रमाणांतर गोचरार्थकम् इति प्रतिपाद्यमाने इति साध्यमाने मम माता वंध्या इतिवत् वदतो व्याघातः संभवति। अतः वेदस्य पौरुषेयत्वं साधयितुं न शक्यते। पुनः यदुक्तं परमेश्वरः भक्तानुग्रहार्थं लीलया एव विग्रहं धारयन् वेदं रचयति इति तदपि असाधु। यतो हि तदापि अतीन्द्रियार्थदर्शनम् ईश्वरस्य न संभवति। देशकालस्वभावविप्रकृष्टार्थग्रहणोपायाभावात् इति ते कथयन्ति। ननु ईश्वरस्य इन्द्रियेषु तथाविधं सामर्थ्यं कल्प्यते येन तथाविधं ज्ञानम् ईश्वरस्य स्यात् इत्यपि वक्तुं न शक्यते। यतो हि कल्पना सर्वदा दृष्टानुसारिणीव भवेत्। लोके यः यत्सामर्थ्यविशिष्टः दृष्टः स सर्वोऽपि स्वविषयान् अनतिक्रम्य एव दूरसूक्ष्मादिदृष्टो कारणं भवति। न हि कदाचिदपि श्रोत्रेण रूपं गृह्यते। तत्र कुमारिलभट्टपादैः एवम् उच्यते, यत्राप्यतिशयो दृष्टः सस्वार्थानिति लङ्घनात् दूरसूक्ष्मादिदृष्टो स्यात् न रूपे श्रोत्रवृत्तिता इति। अतः परमेश्वरः लीलाविग्रहं धारयन् वेदं रचयति इति कथनम् अयुक्तम्। पुनः काठक कलाप तैत्तिर्यादिसमाख्याः ये शब्दाः प्रोक्ताः तेऽपि तत्तद् अध्ययनसम्प्रदायकर्तृत्वविषयत्वेन उपपत्स्यन्ते। अर्थात् यद्यपि सासाशाखा कठादीभिः महर्षिभिः न प्रोक्ता, तथापि सासाशाखा तत्तद् शाखा अध्ययनप्रवक्तृत्वेन तेषु तत्कर्तृत्वम् उपचर्यते। पुनः अनुमानबलात् शब्दस्य अनित्यत्वं सिध्यति, अतः शब्दानित्यत्वात् वेदः पौरुषय इति यदुक्तं तदपि असाधु। यतोहि सोऽयं गकारः इति प्रत्यभिज्ञया शब्दस्य नित्यत्वं सिध्यति। यदि उच्यते इयं प्रत्यभिज्ञा जातिम् अवलम्ब्य भवति, अर्थात् सामान्यनिबन्धना इयं प्रत्यभिज्ञा न तु व्यक्ति अभेदनिबन्धना इति, तदपि असाधु। यतोहि प्रत्यभिज्ञा सर्वदा व्यक्त्यभेदनिबन्धना एव भवति इति उत्सर्गः। यत्र च बलवद्बाधकं वर्तते तत्र व्यविचारः इति कल्प्यते। बलवद्बाधकं नाम दृढतरप्रमाणान्तरेण व्यक्तिभेदनिश्चयः, यथा सोऽयं केशः इत्यादौ। न हि क्वचित् उपलभ्यमानः व्यविचारः नियमायते, अर्थात् कुत्रचित् व्यविचारः दृष्टः तेन नियमव्यविचारम् अवगम्य तावता यत्र व्यविचारः नास्ति तत्रापि व्यविचारकल्पनम् अयुक्तमेव भवति। एवं सर्वं पर्यालोच्यमाने वेदः अपौरुषेयः इव भवति इति मीमांसकाः कथयन्ति। ननु वेदा अद्वैतिनामत्र कः पन्था इति चेत्, वेदान्तिनः वेदाः अपौरुषेयाः इति कथयन्ति। तत्र अयं विचारः वेदान्ते कथं सम्प्राप्तः इति चेत्, एवं हि शास्त्रारम्भः आदौ अथातो ब्रह्मजिज्ञासा इति ब्रह्मजिज्ञासा प्रतिज्ञाता, ततश्च जन्माद्यस्य यतः इति ब्रह्मलक्षणं प्रोक्तम्। तच्च लक्षणं नाम सकलजगज्जन्मादिकारणत्वरूपं लक्षणं ब्रह्मणः न सम्भवति इति काचित् आक्षेपः भवति, इति शङ्का भवति। कथमिति चेत्, तत्र वेदस्य नित्यत्वेन वेदकर्तृत्वं ब्रह्मणः न सम्भवति इति शङ्कितुः आशयः। अतः ननु भवतु एवं, नाम वेदं प्रति ब्रह्मणः कर्तृत्वं मास्तु, इतरजगत्कारणं प्रति ब्रह्मणः कर्तृत्वं तु भविष्यति एव इति चेत्, तत्र एवं वक्तुं न शक्यते। यतोहि ब्रह्मणः सर्वज्ञत्वं सर्वशक्तित्वं च सकलजगत्कारणत्वादेव सिध्यति। अतः शास्त्रयोनित्वं ब्रह्मणः प्रतिपाद्यते। शास्त्रमत्र अनेकविद्यास्थानोपबृंहितः प्रदीपवत् सर्वार्थवद्योतनशीलः सर्वज्ञकल्पः ऋगादिवेदः, तस्य योनिः कारणं ब्रह्म इत्यर्थः। नाम सः वेदं रचयति। कथं रचयति इति चेत्, निःश्वसितमिव इति उच्यते। निःश्वसितमिव इत्यस्य कः आशयः? लीलान्यायेन अप्रयत्नेनैव इति आशयः। अप्रयत्नेन नाम सर्वथा प्रयत्नः नास्ति इति नास्ति, अत्यन्तम् अल्पः प्रयत्नः अस्ति। तथा हि श्रुतिः अस्य महतो भूतस्य निःश्वसितम् एतद् ऋग्वेदः इत्यादि श्रुतिः। पुनः किञ्च यद्यद्विस्तारार्थं शास्त्रं यस्मात् पुरुषविशेषात् सम्भवति सः ततोऽधिकतरविज्ञानः इति लौकिकी व्याप्तिः। यथा अष्टाध्यायीं पाणिनिः रचयति नाम अष्टाध्यायी गताः ये अर्थाः तेभ्यः अधिकार्थज्ञानवान् अवश्यं स्यात् पाणिनिः, उक्तेः ज्ञानार्थत्वम् इति हि नियमः। अतः
एवं भूतः सर्वार्थ प्रकाशकः वेदः सः परमात्मना सृज्यते नाम अवश्यमेव स परमात्मा ततः अधिकतर विज्ञानः स्यात् इति परमात्मनः सर्वज्ञत्वं दृढीयते दृढीक्रियते। पुनः अपरः एकः विषयः अस्ति यत् वेदान्तीनां नये वेदाः अनित्याः तत्र अनित्याः नाम नैयायिकानां यादृशम् अनित्यत्वम् अभिप्रेतमस्ति तादृशम् अनित्यत्वं वेदान्तिभिः नाभिप्रे न इष्यते। नैयायिकाः अनित्यत्वं नाम क्षणिकत्वमिति वदन्ति तच्च नाद्रियते यतोहि यः एव वेदः देवदत्तेन अधीतः सः एव वेदः यज्ञदत्तेनापि अधीतः इति प्रत्यभिज्ञया वेदस्य नित्यत्वम् अवगम्यते तच्च नित्यत्वं वेदादीनामिव आकाशादीनामिव प्रलयकालपर्यन्तं स्थायित्वम् इति अभ्युपेयम् अत एव च नित्यत्वम् इति सूत्रमपि अत्र प्रमाणं भवति। तथा च सृष्ट्यादौ परमात्मना वेदः सृज्यते स च वेदः प्रलयकालपर्यन्तं तथैव तिष्ठति मध्ये पुनः पुनः उत्पत्तिविनाशौ न स्तः। एवं परमात्मा स्वकृतपूर्वकल्पीयक्रमसजातीयक्रमवन्तं वेदराशिं तदर्थांश्च युगपज्जानन्नेव वेदं सृजति। अत्र प्रश्नः भवति यदि परमात्मा वेदं सृजति इति उच्यते तदा तत्र किं परमात्मनः स्वातन्त्र्यमस्ति वेदसर्जने? यदि स्वातन्त्र्यम् अस्ति इति उच्यते तदा वेदस्य निरपेक्षं प्रामाण्यं बाध्येत यतोहि स्वातन्त्रः सः यथा कथञ्चित् वेदं रचयितुं शक्नोति। अथवा परमात्मा वेदं स्मृत्वा उपदिशति इति वा वक्तव्यं? स न करोति इत्यर्थः। तदा वेदान्तिनः कथयन्ति एवं नास्ति धाता यथा पूर्वम् अकल्पयत् इति श्रुत्या पूर्वकल्पे यत् यथा अस्ति तदस्मिन्नपि कल्पे परमात्मा तथैव सृजति वेदमपि तथैव सृजति तत्र परमात्मनः स्वातन्त्र्यं नास्ति। स्वातन्त्र्यं नास्ति नाम इत्यस्य कः आशयः? स नूतनाम् आनुपूर्वीं न रचयति। पूर्वस्मिन् कल्पे यादृशी यथाभूत आनुपूर्वीवान् वेदः तथाभूतमेव वेदं स अस्मिन्नपि कल्पे सृजति। तत्र ईषदपि व्यत्ययः नास्ति स्वरे वा वर्णे वा ईषदपि व्यत्ययः न सम्भवति। कथमेवं व्यत्ययः भवतु तेन का क्षतिः इति चेत् यदि ईषदपि व्यत्ययः तत्र स्वीक्रियते तदा वेदे स्वरे वर्णे वा ईषदपि अन्यथाभावे अर्थः पूर्णतया अन्यरूपेण प्रतीयते यथा प्रसिद्धः वृत्तान्तः इन्द्रशत्रुर्वर्धस्व इति यत्र स्वरतः व्यत्ययात् सः अर्थः पूर्णतः एव अन्यथारूपेण प्रतीतः अतः सः वृत्तान्तः प्रसिद्धः एव। एवं च परमात्मा यद्यपि वेदं सृजति तथापि तत्र तस्य स्वातन्त्र्यं नास्ति स यथाभूत आनुपूर्वी आसीत् पूर्वं तथाभूत आनुपूर्वविशिष्टमेव वेदं सृजति। इदं स्वीक्रियते चेत् तत् मीमांसकैः अपि इष्टं भवति यतोहि कुमारिलभट्टपादैः उच्यते यत्नतः प्रतिषेध्यानः पुरुषाणां प्रयत्नता इति पुरुषाणां स्वतन्त्रता इति। अत्र मीमांसकानां कश्चन आक्षेपः भवति यदि सृष्टिप्रलयौ स्तः तदा अयं प्रपञ्चः युक्तः भाति तौ च न स्तः तेषां हि सिद्धान्तः न कदाचित् अनिदृशं जगदिति। यानि च सृष्टिप्रलयपराणि वाक्यानि तानि अर्थवादभूतानि इति कृत्वा न स्वार्थपराणि इति ते कथयन्ति। वेदान्तिनः अत्र कथयन्ति अवश्यमेव सृष्टिप्रलयौ अङ्गीकार्यौ कथमिति चेत् श्रुतिषु इतिहासपुराणादिषु च बहुधा तयोः प्रतिपादनात् अतः स्तः सृष्टिप्रलयौ एवं च सृष्ट्यादौ वेदः एवं च सृष्ट्यादौ परमात्मा वेदं सृजति तच्च प्रलयकालपर्यन्तं तिष्ठति। अतः अनित्यः वेदः अपौरुषेयश्च अपौरुषेयत्वं कथमिति चेत् तत्र स्वसजातीय उच्चारण अनपेक्षोच्चारण विषयत्वाभावेन तत्र अपौरुषेयत्वं सिद्ध्यति इत्युक्त्वा अत्रैव विरमामि। वेदे आप्तप्रामाण्यं वक्तुं न शक्यते तत्र नैयायिकैः यदनुमानमुच्यते वेदवाक्यानि आप्तपरिणीतानि वाक्यसमूहत्वात् भारवादिवाक्यवद् तत्र कः भेदः इति चेत् तत्र नैयायिकाः तत्र स्वातन्त्र्यमिच्छन्ति
नाम नैयायिका नैयायिकानां नये ईश्वरस्य वेदरचने स्वातन्त्र्यमस्ति स यथा कथञ्चित् वेदं स्रष्टुं प्रभवति अस्ति इति वक्तव्यम् तत् न जानामि वस्तुतः तत्र तथा वक्तव्यं चेत् ये अयं विचारः न विचारितः मया न विचारितः इत्येव तदुक्तं तत्र वेदाय मीमांसकैः यद् अनुमानं दीयते वेदः अपौरुषेयः सम्प्रदायविच्छेदस्य इति अस्मर्यमाणकर्तृकत्वमिति तत्र नैयायिकानां प्रश्नो भवति यत् अस्मर्यमाणकर्तृकत्वं नाम किं नाम किम् अस्मरणगोचरकर्तृकत्वम् अस्मर्यमाणकर्तृकत्वम् अथवा अप्रमीयमाणकर्तृकत्वमिति तत्र अप्रमीयमाणकर्तृकत्वमिति वक्तुं न शक्यते यतोहि अस्य महतो भूतस्य निश्वसितम् एतद् यदृग्वेदः इत्यादि ईश्वरविषयिणी प्रमा विद्यते पुनः यदि उच्यते अस्मरणगोचरकर्तृकत्वमिति तदापि प्रश्नो भवति किम् एकेन स ईश्वरः वेदकर्ता न स्मर्यते अथवा अनेकैः अधुना एकेन यदि उच्यते तदा मुक्तिकोक्तिषु व्यविचारः भवति यदि उच्यते अनेकैः न स्मर्यते इति तदापि किं भवति अनेकैः न स्मर्यते इति सर्वज्ञात् अन्यः कथं जानीयात् अतः एवं कृत्वा सः हेतुः पक्षे नास्ति इति कृत्वा स्वरूपासिद्धः अयं हेतुः इति कथ्यते कथयन्ति आमां सत्यम् अपौरुषेयः तर्हि अपौरुषेयः कथमिति चेत् तत् पौरुषेयत्वं नाम किं तत् स्वसजातीय उच्चारण अनपेक्षोच्चारणविषयत्वम् इति ते कथयन्ति तथा तु वेदे न सम्भवति यतोहि परमात्मा स्वसजातीयवेदमेव पुनः सृजति अतः स्वसजातीय उच्चारण अनपेक्षोच्चारणविषयत्वं न घटते अतः अपौरुषेयः इति अरणविषय पौरुषेयत्वं तन्नास्ति सत्यं यथास्ति तथैव उच्यते ईषदपि व्यत्ययः तत्र न सम्भवति पूर्वस्मिन् कल्पे यथा वेदः अस्ति अस्मिन्नपि कल्पे तथैव वेदः अस्ति इति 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 एव अस्ति मयापि तत् चिन्तितं नाम अहम् अत्र कथयामि न वा इति मयापि चिन्तनमासीत् अन्या युक्तिः मया एवंविधा अन्या श्रुतिः न दृष्टा अस्ति अधुनापि नाम यथा धाता यथा पूर्वम् अकल्पयति इति श्रुतिवत् युक्तिः वक्तुं शक्यते यतोहि यद् मया उक्तं यदि ईषदपि अन्यथा भावः भवति चेत् तर्हि अर्थे भेदः भवति पुनः अस्मिन् कल्पे यदि स्वर्गकामः इष्टसाधनः तर्हि किं स किं परस्मिन् कल्पे अनिष्टसाधनः भवति परस्मिन् कल्पे अनिष्टसाधनः भवति अनिष्टसाधनं भवति न भवति यागादिकं सत्यं ब्रह्महत्या यायति वा वक्तुं शक्यते ब्रह्महत्या यजत इत्येव वक्तुं शक्यते कदाचित् नाम यदि तथा स्वीक्रियते परिवर्तनं यदि सम्भवति इति स्वीक्रियते तर्हि अस्मिन् कल्पे ब्रह्महत्या पापकारिणी इति उच्यते परस्मिन् कल्पे कदाचित् सा शुभकारिणी इत्यपि वक्तुं शक्यते किम् ईश्वरः तत् ईश्वरः एवं न वदेत् प्रथमतः ईश्वरः एवं न वदेत् भक्ति न वा इति परं विचारणीयः विषयः परन्तु प्रथमं न वदेत् किं कस्य आरम्भः वेदस्य सत्यं तदेव सृष्टिः अनादिरस्ति अतः कदा आरब्धमिति वक्तुं न शक्यते सत्यं परन्तु
सृष्टि अनादि अस्ति खलु नाम सृष्टि तस्य आदि वक्तुं आदित्वं नास्ति अनादि तर्हि तदा कदा आरब्धम् इति वक्तुं न शक्यते न सत्यं तदपि वक्तुं शक्यते न यदि यदि आरम्भः तर्हि तदा प्रकाशनस्य आरम्भः न इत्येव पुनः वेदस्य आरम्भः तदपि प्रकाशनम् इति वार्ता ग्रहीतव्या यदि प्रभाताय उत्तमया रीत्या विचारम् उपस्थापितवते पुनः पुनः भूयो भूयः धन्यवादाः अद्य शारदाशास्त्रार्थसभायाः अस्याः सर्वेऽपि समागत्य आचार्याः शिष्याश्च मण्डनं कृतवन्तः अतः सर्वेभ्यः अपि धन्यवादाः शान्तिपाठेन अस्याः सभायाः समाप्तिं वयं कुर्मः हरिः ॐ आप्यायन्तु महाङ्गानि वा प्राणश्चक्षुश्रोत्रमथो बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदं माहं ब्रह्म निराकुर्यां मा ब्रह्म निराकरोत् अनिराकरणमस्त्वनिराकरणं मे अस्तु तदात्मनि निरते य उपनिषत्सु धर्मास्ते मयि सन्तु ते मयि सन्तु ॐ शान्ति शान्ति शान्तिः हरिः ॐ तत्सत् श्रीरामकृष्णार्पणमस्तु। सारदां प्रणमाम्यहम्।